मुनित्रयं नमस्कृत्य तदुक्तेः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। प्रतिपरिसमनुभ्योक्ष्णः इति गणसूत्रे वयं स्मः। तत्र परोक्षम् इति रूपं गतदिने अस्माभिः साधितमस्ति। इदानीं परोक्षाक्रिया इति कश्चन प्रयोगः संस्कृतवाङ्मये वर्तते। परोक्षाक्रिया इति परोक्षम् इति वक्तव्यं खलु। अक्ष्णः परम् इति विग्रहे परोक्षम् इति वक्तव्यं। कथं परोक्षा इति चेत् उच्यते परोक्षम् अस्य अस्ति इति विग्रहे अथवा परोक्षम् अस्याः अस्ति इति विग्रहे परोक्ष इति शब्दात् अर्ष आदिभ्योच् इति सूत्रेण अच् प्रत्यये स्त्रीलिङ्गे परोक्षा इति रूपं भवति। अतः परोक्षा क्रिया इति वर्तते। अग्रे अस्माभिः समासान्तविधायकं सूत्रं पठनीयमस्ति। तत्र एकं समासान्तविधायकं सूत्रम् अनश्च इति। अनः च इति पदच्छेदः द्विपदं सूत्रम्। अनः इति अन् इति शब्दस्य पञ्चमी विभक्ति एकवचनं च इति अव्ययम्। अव्ययीभावे शरत्प्रवृत्तिभ्यः इति सूत्रात् अव्ययीभावे इति पदमनुवर्तते। राजाः सखिभ्यश्टच् इति सूत्रात् टच् इति अनुवर्तते। अनः इति पञ्चम्यन्तम् अव्ययीभावात् इति अव्ययीभावे इति सूत्रात् अव्ययीभावात् इति अनुवर्तते। अव्ययीभावे शरत्प्रवृत्तिभ्यः इति सूत्रात् अव्ययीभावात् इति अनुवर्तते। अनः इति अव्ययीभावात् इत्यस्य विशेषणम्। अतः येन विधिस्तदन्तस्य इति सूत्रेण तदन्तविधिः। एवञ्च अनश्च इति सूत्रस्य अर्थः फलति अन्नन्तात् अव्ययीभावात् टच् स्यात् इति। तत्रैव द्वितीयं सूत्रमस्ति नस्तद्धिते। नः तद्धिते इति पदच्छेदः द्विपदं सूत्रम्। नः इति नु इति शब्दस्य षष्ठी विभक्ति एकवचनं। तद्धिते इति तद्धित इति शब्दस्य सप्तमी विभक्ति एकवचनम्। भस्य इति अधिक्रियते। टेः इति सूत्रम् अत्र अनुवर्तते। अल्लोपो नः इति सूत्रात् लोपः इति प्रथमान्तं पदमनुवर्तते। एवञ्च नस्तद्धिते इति सूत्रेण लोपः विधीयते। नः इति भस्य इत्यस्य विशेषणम्। अतः तदन्तविधिः येन विधिस्तदन्तस्य इति सूत्रेण। एवञ्च नस्तद्धिते इति सूत्रस्य अर्थः इत्थं फलति नान्तस्य भस्य तेर्लोपस्यात् तद्धिते इति। एतत्तु मनसि धर्तव्यं। समासान्ताः ये प्रत्ययाः सन्ति तेषां सर्वेषामपि प्रत्ययानां तद्धितः इति संज्ञा वर्तते। ये समासान्तप्रत्ययाः तेषां सर्वेषामपि तद्धितः इति संज्ञा वर्तते। अस्य सूत्रस्य उदाहरणम् उपराजम् अध्यात्मम् इति। उपराजम् इत्यत्र राज्ञः समीपे इति लौकिकविग्रहवाक्यं। राजन् ङस् उपसु इति अलौकिकविग्रहवाक्यम्। अत्र अव्ययं विभक्ति इति सूत्रेण समीपार्थे अव्ययीभावः। ह्यः मया उक्तम् अलौकिकविग्रहवाक्ये एव समासान्तप्रत्ययः भवति इति। राजन् ङस् उपसु इति अव्ययं विभक्ति इति सूत्रेण समासे जायमाने तस्मिन्नेव समये अनश्च इति सूत्रेण समासान्तः टच् प्रत्ययः। अत्र पश्यतु अन्नन्तमस्ति राजन् इति। अन्नन्तात् अव्ययीभावात् टच् स्यात् इति। राजन् ङस् उपसु टच्। अत्र हलन्त्यं छुटु आ इति अवशिष्यते। राजन् उप आ। इदानीम् उप इत्यस्य उपसर्जनसंज्ञायां पूर्वनिपाते उपराजन् आ इति जातम्। मेलने उपराजन् आ इति जातम्। इदानीं कृत्तद्धितसमासाश्च इति विशिष्टात् प्रातिपदिकसंज्ञायां सुबुत्पत्तौ उपराजन् अ इति स्थिते नस्तद्धिते। अत्र पश्यतु उपराजन् इत्यत्र अन्नन्तमस्ति नान्तमस्ति। नान्तस्य भस्य टेर्लोपः स्यात्। अन् इत्यस्य टिसंज्ञा वर्तते। टिसंज्ञाविधायकं सूत्रम् अचोन्त्यादि टि। अचां मध्ये यो अन्त्यः सः अचां मध्ये यो अन्त्यः आदिः अच् यस्य तट्टिसंज्ञं स्यात्। उपराजन् इत्यत्र अन्त्यः अच् जकारोत्तरवर्ति अकारः सः आदिः यस्य नकारस्य सः अकारः आदिः। अतः अन् इत्यस्य टी इति संज्ञा।
अन् इत्यस्य लोपः नस्तद्धिते इति सूत्रेण अयं समासान्तः टच् प्रत्ययः तस्य तद्धितः इति संज्ञा वर्तते नान्तस्य भस्य टेर्लोपः स्यात् इति टिलोपे उपराज उपराज सु इदानीम् अमादेशे अदन्तम् इदम् अतः उपराज अमिपूर्वः उपराजम् अध्यात्मम् इत्यत्र आत्मनि इति लौकिकविग्रहवाक्यम् आत्मनि अधिसु इति अलौकिकविग्रहवाक्यम् अव्ययं विभक्ति इति सूत्रेण विभक्त्यर्थे अव्ययीभावसमासः आत्मन् इति अन्नन्तमस्ति अतः अनश्च इति सूत्रेण समासान्तः टच् प्रत्ययः आत्मनि अधिसु टच् आत्मन् अधि अ इति जातम् इदानीम् अधि इत्यस्य पूर्वनिपाते अधि आत्मन् अ इदानीम् इकार आकारयोः इको एणचि इति सूत्रेण एणादेशे अध्यात्मन् अ इति अस्ति अन्नन्तमस्ति अत्र अतः नस्तद्धिते नान्तस्य भस्य टेर्लोपः स्यात् इति अत्रापि अन् इत्यस्य लोपः अध्यात्म अ मेलने अध्यात्म इदानीम् अदन्तं जातं सु प्रत्यये तस्य नाव्ययीभावादतुं तो पञ्चम्यः इत्यनेन अमादेशे अमिपूर्वः इत्यनेन पूर्वरूपे अध्यात्मम् इति रूपं सिद्ध्यति द्वितीयं सूत्रम् अद्य नपुंसकादन्यतरस्याम् इति नपुंसकात् अन्यतरस्याम् इति पदच्छेदः द्विपदं सूत्रम् नपुंसकात् इति नपुंसक इति शब्दात् पञ्चमी विभक्ति एकवचनम् अन्यतरस्याम् इति विभक्तिप्रतिरूपकम् अव्ययम् राजासकिभ्यष्टच् इति सूत्रात् टच् इति अनुवर्तते अनश्च इति सूत्रात् अनः इति पञ्चम्यन्तं पदम् अनुवर्तते अव्ययीभावे शरत्प्रभृतिभ्यः इति सूत्रात् अव्ययीभावे इति पदम् अनुवर्तते अनः इति नपुंसकादित्यस्य विशेषणम् अतः तदन्तविधिः अन्नन्तात् इति नपुंसकात् इति अव्ययीभावात् इत्यस्य विशेषणम् अव्ययीभावे इति अनुवृत्तं पञ्चम्या परिणम्यते अव्ययीभावात् इति नपुंसकात् एवञ्च अन्नन्तं यत् क्लीबं तदन्तात् अव्ययीभावात् टज्वा स्यात् इति सूत्रार्थः फलति राजासकिभ्यष्टच् इति सूत्रात् टच् इति अनुवर्तते अन्नन्तं भवेत् तत् नपुंसके स्यात् अन्नन्तं तदन्तात् अव्ययीभावात् टच् विकल्पेन भवति उदाहरणम् उपचर्मम् उपचर्मा इति अत्र टच् विकल्पेन मनसि धरन्तु चर्मन् इति अयम् अन्नन्तः वर्तते चर्मन् नपुंसकलिङ्गे वर्तते चर्म चर्मणि चर्माणि इति चर्मणः समीपम् इति लौकिकविग्रहवाक्यं चर्मन् ङस् उपासु इति अलौकिकविग्रहवाक्यम् अत्र नपुंसकादन्यतरस्याम् इति सूत्रेण विकल्पेन टच् समासान्तः प्रत्ययः टच् प्रत्ययः भवति इति पक्षे मया उच्यते सम्प्रति चर्मन् उप अ इति अस्ति इदानीं उप इत्यस्य उपसर्जनसंज्ञायां पूर्वनिपाते उपचर्मन् अ इति जातम् एवं स्थिते नस्तद्धिते नान्तस्य बस्य टेर्लोपः स्यात् इति अन् इत्यस्य लोपः उपचर्म अ इति जातम् उपचर्म इदानीं सु तस्य नाव्ययीभावात् इति अमिपूर्वः उपचर्मम् तर्हि टच् समासान्तः प्रत्ययः न भवति चेत् किं रूपं भवितुमर्हति तत् कथं सिद्ध्यति इति चेत् इदानीं पश्यतु उपचर्मन् ङस् उपासु चर्मन् ङस् उपासु इति अस्ति इदानीम् अन्यत् सर्वं तथैव नपुंसकादन्यतरस्याम् इति समासान्तः टच् प्रत्ययः न भवति इति पक्षे उपचर्मन् इति वर्तते उपचर्मन् इति जातम् इदानीम् उपचर्मन् इत्यस्मात् सुप्रत्यये इदानीम् अदन्तं नास्ति नकारान्तं वर्तते इदं प्रातिपदिकम् अतः अव्ययीभावश्च इत्यनेन इत्यादिकृतेषु अव्ययादाप्सुपः इति सुपः लुकि प्राप्ते उपचर्मन् इति जाते सुप्तिङन्तं पदम् इत्यनेन उपचर्मन् इत्यस्य पदसंज्ञायां नलोपः प्रातिपदिकान्तस्य प्रातिपदिकसंज्ञकं यत् पदं तदन्तस्य नस्य लोपः स्यात् इति नकारस्य लोपे उपचर्म इति रूपं सिद्ध्यति अग्रे सूत्रं नदी पौर्णमास्याग्रहायिणीभ्यः इति नदी पौर्णमास्याग्रहायिणीभ्यः इति एकपदं सूत्रं नदी पौर्णमास्याग्रहायिणीभ्यः इति पञ्चमी विभक्ति बहुवचनम्
अत्र सूत्रे नपुंसकादन्यतरस्याम् इति सूत्रात् अन्यतरस्याम् इति अनुवर्तते। अव्ययीभावे शरत्प्रभृतिभ्यः इति सूत्रात् अव्ययीभावे इति पदं पञ्चम्यन्ततया विप्रीणमय्य अनुवर्तते। राजासखिभ्यश्टच् इति सूत्रात् टच् इति पदम् अनुवर्तते। एवञ्च एतेभ्यः नदी नदी पौर्णमासी आग्रहायणे त्रयः शब्दाः अत्र सन्ति। एतेभ्यः शब्देभ्यः टच् वा स्यात्। एतेभ्यः शब्देभ्यः समासान्तः टच् वा स्यात्। उपनदम् उपनदी, उपपौर्णमासम् उपपौर्णमासी, उपाग्रहायणे उपाग्रहायणम् उपाग्रहायणे इति अहम् एकं रूपं साधयामि, अन्यत् सर्वं तथैव भवद्भिः साधनीयमस्ति। उपनदम् उपनदी इति रूपम् अहं साधयामि। नद्याः समीपे अथवा नद्याः समीपम् इति लौकिकविग्रहवाक्यं, नदी ङस् उपसु इति अलौकिकविग्रहवाक्यं। तत्र नदी पौर्णमास्याग्रहायिणीभ्यः इत्यनेन समासान्तः टच् प्रत्ययः भवति इति पक्षे नदी ङस् उपसु टच् इति अस्ति। इदानीम् अनुबन्धकार्येषु कृतेषु नदी उप आ इति जातम्। उप इत्यस्य उपसर्जनसंज्ञा उपनदी आ इति अस्ति। इदानीम् उपनदी आ इति स्थिते यस्येति च ह्यः अपि एतत् सूत्रमागतं। भस्य अजादिप्रत्ययपरे पूर्वस्य भसंज्ञा भवति। भस्य इवर्णावरणयोः लोपः स्यात् ईकारे तद्धिते च परे। अयमकारः अयं टच् प्रत्ययः तद्धितः। अतः ईकारस्य लोपे उपनद् आ इति जातं। मेलने उपनदा उपनदा सु अदन्तम् इदं प्रातिपदिकमिति कृत्वा सुपः लुकि प्राप्ते नाव्ययीभावादतुं तो पञ्चम्यः इत्यनेन अम्भावे अमिपूर्वः इत्यनेन पूर्वरूपे उपनदम्। एवमेव उपपौर्णमासम् उपाग्रहायणम् इति रूपम्। टच् प्रत्ययः न भवति इति पक्षे उपनदी इति अस्ति। इदानीम् अत्र उपनदीसु इति स्थिते अव्ययीभावश्च इति नपुंसकत्वं ह्रस्वोनुपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वे उपनदी। सुप्रत्ययस्य अव्ययादाप्सु नाव्ययीभावात् इति अम्भावः अत्र न भवति। अव्ययादाप्सुपः इत्यनेन सुपः लुक् भवति। अम् न भवति। कुतः इत्युक्ते अदन्तं नास्ति। उपनदी। एवमेव उपपौर्णमासी उपाग्रहायणे इति। अग्रे झयः इति सूत्रम्। झयः इति एकपदं सूत्रम्। झयि अत्र प्रत्याहारः झ भ घ ढ ध जबगडद ख फ छ ठ थ चटत कप इति वर्गस्य चतुर्थ तृतीय द्वितीय प्रथमवर्णाः प्रथम द्वितीय तृतीय चतुर्थवर्णाः गृह्यन्ते। क ख ग घ च छ ज झ ट ठ ड ढ त थ द ध प फ ब भ इति। झयि नाम प्रत्याहारः झयः इति पञ्चमे एकवचनं। नपुंसकादन्यतरस्यामिति सूत्रात् अन्यतरस्यामिति अनुवर्तते। अव्ययीभावे शरत्प्रभृतिभ्यः इति सूत्रात् अव्ययीभावे इति पदम् अनुवर्तते। पञ्चम्यन्ततया विपरिणमय्य अनुवर्तते अव्ययीभावादिति। राजासखिभ्यश्टच् इत्यतः टच् इति अनुवर्तते। झयः इति अव्ययीभावादित्यस्य विशेषणम्, अतः तदन्तविधिः। झयन्तात् अव्ययीभावात् टच् वा स्यात् इति। उपसमिधम् उपसमित् इति। अत्र पश्यतु समिध इति शब्दः धकारान्तः। धकारः झयि प्रत्याहारे अस्ति खलु, अतः झयः इति सूत्रेण टच् विकल्पेन भवति। समिधः समीपम् इति लौकिकविग्रहवाक्यं। समिध ङस् उपसु इति अलौकिकविग्रहवाक्यम्। अव्ययं विभक्ति इति समीपार्थे अव्ययीभावसमासः। तत्र समिध ङस् उपसु इति स्थिते झटिति अत्र झयः इति सूत्रेण टच् प्रत्ययः अनुबन्धलोपे उप इत्यस्य उपसर्जनसंज्ञायां पूर्वनिपाते उपसमिध आ इति जाते। उपसमिध आ इदानीम् उपसमिधा अदन्तमस्ति। अतः सुपः लुकि प्राप्ते नाव्ययीभावदतुं तो पञ्चम्यः इति अम्भावे अमिपूर्वः उपसमिधम्। समिधः समीप्यम् उपसमिधम्। अम्भावः न भवति चेत् उपसमिध इति जातम्। उपसमिध सु इदानीम् अदन्तं नास्ति, अतः अव्ययादाप्सुपः इत्यनेन सुपः लुकि जष्ट्वत्यर्थे उपसमिध इति स्थिते इदानीं जष्ट्वं भवति। झलां जशोन्ते पदान्ते झलां जशः स्युः इति उपसमिध इति जातं। वावसाने अवसाने झलां चरः स्युः इति वावसाने इति सूत्रेण चर् दकारस्य चर् तकारः उपसमित् इति। अग्रे
सूत्रं गिरेश्च सेनकस्य इति गिरेः च सेनकस्य इति त्रिपदं सूत्रं गिरेः इति पञ्चमी विभक्ति एकवचनं च इति अव्ययं सेनकस्य इति षष्ठी विभक्ति एकवचनम् अत्र सेनकः नाम ऋषिः यथा गार्ग्यः नाम ऋषिः पाणिनिः नाम ऋषिः एवं शाकल्यः नाम ऋषिः तद्वत् सेनकः इत्यपि ऋषिः वर्तते अत्र नपुंसकादन्यतरस्यामिति सूत्रात् अन्यतरस्यामिति अनुवर्तते अव्ययीभावे शरत्प्रवृत्तिभ्यः इति सूत्रात् अव्ययीभावे इति पदमनुवर्तते राजास्सखिभ्यश्टच् इति सूत्रात् टच् इति अनुवर्तते गिरेः इति अव्ययीभावादित्यस्य विशेषणम् अतः तदन्तविधिः गिरियन्तात् अव्ययीभावात् टज्वा स्यात् इति उपगिरम् उपगिरि इति उदाहरणम् अत्र उ इति कर्तव्यम् गिरेः समीपम् इति लौकिकविग्रहवाक्यं गिरिङस् उपसु इति अलौकिकविग्रहवाक्यम् अव्ययं विभक्ति इति सूत्रेण समीपार्थे अव्ययीभावसमासः गिरिङस् उपसु टच् गिरेश्च सेनकस्य गिरियन्तात् तत्पुरुषात् टच् स्यात् उपगिरि इति जातम् इदानीं यस्य इति च इत्यनेन इकारस्य लोपे उपगिर् उपगिरा अदन्तं प्रातिपदिकमिति कृत्वा अव्यादाप्सुपः इति लुकि प्राप्ते नाव्ययीभावात् अम्भावे अमिपूर्वः इति पूर्वरूपे उपगिरम् इति इदानीम् अत्र टच् प्रत्ययः न भवति इति पक्षे टच् प्रत्ययः न भवति इति पक्षे गिरि उपगिरि उपगिरि उपगिरिसु अव्ययीभावश्चेति अव्ययत्वे अव्ययीभावश्चेति ह्रस्वत्वे नपुंसकत्वे ह्रस्वोनुपुंसकिति ह्रस्वत्वे अव्ययीभावश्चेति अव्ययत्वे अव्ययादाप्सुपः इति सुपः लुकि उपगिरि उपगिरि इति रूपम् इति अव्ययीभावसमासप्रकरणम् एवञ्च अव्ययीभावसमासप्रकरणं भवतां समाप्तं गृहकार्यं ददामि परोक्षा इति रूपं कथं सिद्ध्यति द्वितीयः प्रश्नः अनश्च इति सूत्रस्य उदाहरणं किम् तृतीयः नस्तद्धिते इति सूत्रं यथा ग्रन्थं व्याख्यात अध्यात्मम् इति रूपं साधयत नपुंसकादन्यतरस्याम् इति सूत्रं यथा ग्रन्थं व्याख्यात नदीपूर्णमास्याग्रहायणीभ्यः इति सूत्रेण किं विधीयते झयः इति सूत्रे झै नाम कः झयः इति सूत्रस्य उदाहरणं किम् गिरेश्च सेनकस्य इति सूत्रे सेनकग्रहणं किमर्थम् मुनित्रयं नमस्कृत्य तदुक्तेष्त्रिभावे च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।